कृष्णमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि महासिद्धपदेशा विवेकान्तस्य मूलता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तो विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्ता प्राणिनः केचित् रात्रावन्ता सदा परे केचित् दिवातरा रात्रो प्राणिनस्तुल्यनिश्चयः ज्ञानिनो मया सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यततोभयोः ज्ञानेऽपि सति पश्येतान् पतनवाञ्छामचक्षुः रणमोक्षादितान् मोहान् पीड्यमानान् विक्षुधा मानुषामनुजव्याघ्रसाभिलाषासुरान् प्रति लोभात्मकाराय नन्वेतान् किं न पश्यसि तथापि मता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्त्रीकारिणा तरणात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्यमोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगदेतरचराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरीश्वरी राजो